ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Narayaneeyam Dashakam 5 Shloka 9। एते भूतगणाः एते भूतगणाः एते भूतगणाः तथा इन्द्रियगणाः तथा इन्द्रियगणाः तथा इन्द्रियगणाः तथेन्द्रियगणाः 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 एते भूतगणास्तथेन्द्रियगणा एते भूतगणास्तथेन्द्रियगणा एते भूतगणास्तथेन्द्रियगणा देवाः च देवाः च देवाश्च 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 जाताः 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 पृथक् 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 जाताः पृथक् जाताः पृथक् जाताः पृथक् जाताः पृथक् जाताः पृथक् जाताः पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। एवे भूतगणास्तथेन्द्रियगणा एते भूतेन्द्रगणास्तथेन्द्रियगणा एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् देवाश्च जाताः पृथक् देवाश्च जाताः पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। नो शेकुः भुवन नो शेकुः भुवन नो शेकुः भुवन नो शेकुर्भुवन नो शेकुर्भुवन नो शेकुर्भुवन अण्डनिर्मितिविधौ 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 नो शेकुर्भुवन अण्डनिर्मितिविधौ नो शेकुर्भुवन अण्डनिर्मितिविधौ नो शेकुर्भुवन अण्डनिर्मितिविधौ नो शेकुर्भुवनाण्डनिर्मितिविधौ नो शेकुर्भुवनाण्डनिर्मितिविधौ नो शेकुर्भुवनाण्डनिर्मितिविधौ। देवैः अमीभिः तदा देवैः अमीभिः तदा देवैः अमीभिः तदा देवैरमीभिस्तदा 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 नो शेकुर्भुवनाण्डनिर्मितिविधौ नो शेकुर्भुवनाण्डनिर्मितिविधौ नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा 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 नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक्। नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक्। नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक्। नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविध त्वं नानाविध त्वं नानाविध सूक्तिभिः नुतगुणः सूक्तिभिः नुतगुणः सूक्तिभिः नुतगुणः सूक्तिभिर्नुतगुणः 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 त्वं नानाविध सूक्तिभिर्नुतगुणः त्वं नानाविध सूक्तिभिर्नुतगुणः त्वं नानाविध सूक्तिभिर्नुतगुणः तत्त्वानि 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 अमूनि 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 आविशन् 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 तत्त्वान्यमून्याविशन् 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 त्वं नानाविधसूक्तिभिर्नुतगुणः त्वं नानाविधसूक्तिभिर्नुतगुणः त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् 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 त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्यान्विशन्। चेष्टा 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 शक्तिं शक्तिं शक्तिम् उदीर्य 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 चेष्टा शक्तिमुदीर्य चेष्टा शक्तिमुदीर्य चेष्टा शक्तिमुदीर्य तानि घटयन् तानि घटयन् तानि घटयन् चेष्टा शक्तिमुदीर्य चेष्टा शक्तिमुदीर्य चेष्टा शक्तिमुदीर्य तानि घटयन् तानि घटयन् तानि घटयन् हैरण्यम् अण्डं हैरण्यम् अण्डं हैरण्यमण्डं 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 व्यधाः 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 चेष्टा शक्तिमुदीर्य तानि घटयन् चेष्टा शक्तिमुदीर्य तानि घटयन् चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः हैरण्यमण्डं व्यधाः हैरण्यमण्डं व्यधाः चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्यान्विशन् त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् एते भूतगणास्तथेन्द्रियगणाः देवाश्च जाताः पृथक् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा एते भूतगणास्तथेन्द्रियगणा। देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं यथाः। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं यथाः। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं यथाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। चेष्टाशक्तिर्मुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुण तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुण तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा। त्वं नानाविधसूक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन्। चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं यथाः।